हरिः ओम इडादेवहुर्मनुर्यज्ञनिर्मृहस्पतिरुक्ता मदा निशगुं शिशुदिश्वे देवाः सूक्तवाच पृथिवी मातर्मामा हिगुंसिर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नु मुदन्तो ओम शान्तिः नमः। ओम नमस्ते रुद्रमन्यव उदोत ईशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषुः शिवतमा शिवं बभूव ते धनुः शिवा शरव्या यातवतया नो रुद्रमुडया याते रुद्रशिवा तनूरघोरा पापकाशिनी दया नस्तनुवा शन्तमया गिरिशन्ताभिषाकशीः यामिषुं गिरिशन्तस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहि गुंसिं पुरुषं जगत शिवेन वचसा त्वा गिरिशाच्चा वदामसि यथा नः सर्वमज्जगदयक्ष्मगुं सुमना असत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिषग हैगुंश सर्वान् जम्बयन् सर्वांश्च यातु धान्यः असौ यस्ताम्रो अरुणौ तब्बभ्रुः मंगलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुं हेडयीमहे असौ यो वसर्पति नीलग्रीवो विलोहिता उतैनं गोपा अदृशन्नदृशन्नुदार्या उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मृडुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्च धन्वमस्त्वमुभयोरार्त्नियोर्ज्यां याश्च ते हस्तैषवः पराता भगवो वपा अवदत्यधनुस्वगुं सहस्राक्षसतेषु दे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यं धनुःकपर्दिनो विशल्यो बाणवागुम् उत अनेशन्यस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधा याना तथाय गृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो येषु दिस्तेवारे अस्मिन् निदेहितं नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पतीनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पत्थीनां पतये नमो नमो बब्लुषाय विव्याधिनीनां पतये नमो नमो हरिकेशायोपविधिने पुष्टानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमो सूताय हन्ताय वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय गक्षिणानां पतये नमो नमो भुवन्ते वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नविताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निशुङ्गिणे स्तेनानां पतये नमो नमो निशुङ्गिणे शैशुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायु पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो सुरकाविभ्यो जिगाद्गुं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तं चकृप्रकृन्तानां पतये नमो नमो उष्णीषणे गिरिचराय कुलुञ्चानां पतये नमो नमो इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृच्छद्भ्यश्च वो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्य सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविद्यन्तिभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः वो नमो नमः शत्रुभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमो इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः श्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुशमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च आजिराय च नमः शीघ्रियाय च शीभ्याय च नमः उर्म्याय च चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च अपगल्भ्याय च नमो जघन्याय च बुद्ध्याय च नमः सौम्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्व्याय च खल्याय च नमः श्लोक्याय च आवस्वन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमो आशुषेणाय चाशुरताय च नमः शूराय चावबिन्ददे च नमो वर्मिणे च भरुतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च आनन्वाय च नमो गृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषुङ्गिणे चेषुधिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमः नाद्याय च वैशन्त्याय च नमः कूप्याय चावट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमो इद्रियाय चातप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः
शंगाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अंतरे च अन्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवे च मयोभवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः स्थिरत्याय च कूल्याय च नमः पार्याय च आवार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च आलाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षरणाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गव्यरेष्ठाय च नमः हृदयाय च निवेशप्याय च नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चौलप्याय च नमः उर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय च आबध्नते च नमः अक्खिदते च प्रक्खिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अंधसस्पते दरिद्रनील्लोहिता येषां पुरुषाणां येषां पशूनां मा भेर्मारो मो येषां किञ्चनामत या ते रुद्र शिवा तनुः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मूढजीवसे इभागं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्चं च योश्च मनुराय चे तदश्यां तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानो क्षन्तमानो क्षितं मानो वधिः पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररिरिषाः मानस्तो केतनये मान आयुषी मानो गोषु मानो अश्वेषु रिरिषाः वीरां नानो रुद्र भामितो वधिर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्न उत पूरुषग्ने क्षयद्वीराय नमस्मेते अस्तु रक्षाचनो अधिच देव ब्रूयदाचन शर्म यच्च विबर्हाः सुश्रुतं गर्तसदं युवानं मृगं न भीममुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यं ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणाक्तु परित्वेषस्य दुर्मतिर्गायोः अवस्थिरामगद्भ्यस्तनुष्वमीडवस्तोकाय तनयाय मृडया मीडुष्टमशिवतमशिवो नः सुमना भवा परमे वृक्षम् आयुधं निधाय वृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्र गुम हेतयो नमस्मान्निपन्तुस्ताः सहस्राणि सहस्रदा बाहु वस्तोव हेतयः तासामीशानो भगवः पराचिना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयो जनेव धन्वानि तन्मसि अस्मिन् महत्तर्णवे अन्तरिक्षे भवादि नीलग्रीवा शितिकण्ठा शर्वा अदक्षमाचराः नीलग्रीवा शितिकण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पतां पतिरक्षय ऐलभृदा यव्युधः ये तीर्थानि प्रचरन्ति शुकावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुं सश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं द्विष्मो यश्च नो द्वेष्टितं मोजम्बे ददामि ओं धर्मकमिजामे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमे बन्धनात् मृत्युर्मुक्षिमां मृदात्